आदित्यं प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्ति द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवम् सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। इति श्री आदित्यद्वादशनामस्तोत्रम्। ध्यानम्। नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मदारिणे विरिञ्चि नारायण शङ्करात्मने स्तोत्रम्। ततो युद्धपरिश्रान्तम् समरे चिन्तया स्थितम् रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्य द्रष्टुमभ्यागतोरनम् उपागम्य ब्रवीद्राम अगस्यो भगवान् ऋषिः अगस्योवाच राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वा नरीन्वश्च समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यम् अक्षयं परमं शुभम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धन उत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम् पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्माश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो दनतः कालो यमः सोमो यपाम्पतिः पितरो वसवः साध्यः यश्विनो मरुतो मनुः वायुर्वह्निप्रजाराणा ऋतुकर्ता प्रभाकरः आदित्यः सवितः सूर्यः खगः पूषा गभस्तिमान् सुवर्णो सदृशो भानुः स्वर्णरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तः सप्तिर्मरीचिमान् तिमिरोन्मतनः शम्भुस्त्वष्टा मार्ताण्डांशुमान्
हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितः पुत्रः शङ्कः शिशिरनाशनः व्योमनाथस्त्वमो वेदीरुभ्यजुस्सामपारगः घनवृष्टिरपाम् मित्रो विन्द्यः विधिपिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानाम् पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्याय आदित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमज्ञाय शत्रुघ्नाय मितात्मने कृतज्ञज्ञाय देवाय ज्योतिषाम् पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रवये लोकसाक्षिणे नाशयत्येष वैभूतम् तदैव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रम् च फलम् चैवाग्निहोत्रिणाम् वेदाश्च क्रतवश्चैव क्रतूनाम् फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः तेन मापस्सु कृत्येषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिनावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवम् जगत्पतिम् एतत्त्रिगुणितम् जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणम् त्वम् वदिष्यसि एवमुक्त्वा तदागस्यो जगाम शयतागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा दारायमास सुप्रीतो रागः प्रयतात्मवान् आदित्यम् प्रेक्ष्य जप्त्वा तु परम् हर्षमवाप्तवान् चिराचम्यासु चिर्भूत्वा धनुरादाय वीर्यवान् रावणम् प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वदेतस्य द्रुतो भवेत् अत रविरवद निरीक्ष्य रामम् मुदितमनाः परमम् प्रहृष्यमानः निशिचरपति संशयम् विदित्वा सुरगणमद्य गतो वसस्वरेति इति श्री आदित्यहृदयम्. If you like our videos, please like, share, comment and subscribe.